शीतलास्तोत्रम्। ॐ नमामि शीतलं देवीं राशहस्तं दिगंबरीं मार्जनीकलशोपेतं शूर्पालंकृतमस्तकं। स्कंद उवाच भगवन् देवदेवेश शीतलाय स्तवं शुभं वक्तुमर्हस्य शेषेण विस्फोटकभयापहम्। ईश्वर उवाच वन्देऽहं शीतलं देवीं विस्फोटकभयापहम्। यामासाद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले त्राहि जो ब्रूयाद्दाहपीडिता विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। शीतले जलदग्धस्य पूतिगन्धगतस्य च प्रणष्टचक्षुषः पुंसस्तामाहुर्जीवनौषधम्। शीतले तनुजान् रोगान् नृणां हरसि दुस्त्यजान् विस्फोटकविशीर्णानां त्वमेकामृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संशयम्। न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते। त्वमेका शीतले त्रात्री नान्यं पश्यामि देवतां। मृणालतन्तुसदृशीं नाभिर्मध्ये संस्थितं यस्तं संचिन्तयेद्देवी तस्य मृत्युर्न जायते। यस्तामुदकमध्ये तु ध्यत्वा संपूजयन्नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। अष्टकं शीतला देव्या न देयं यस्य कस्यचित् दातव्यं हि सदा तस्मै भक्तिश्रद्धान्वितो हि यः। इति स्कन्दपुराणे श्रीशीतलास्तोत्रं समाप्तम्। ॐ श्रीशीतलादेव्यै नमः।